अथ षडशीतितमः सर्गः। अथ तस्यामवस्थायाम् लक्ष्मणम् रावणानुजः परेषामहितम् वाक्यमर्थसाधकमब्रवीत्। यदेतद्राक्षसानीकम् मेघश्यामम् विलोक्यते एतदायोध्यताम् शीघ्रम् कपिभिश्च शिलायुधैः। तस्यानीकस्य महतो भेदनेयत लक्ष्मणा राक्षसेन्द्रसुतोऽप्यत्र भिन्ने दृश्यो भविष्यति। सत्त्वमिन्द्राशनिप्रख्यैः शरैरवकिरन्परान् अभिद्रवाशु यावद्वै नैतत्कर्म समाप्यते। जहि वीरदुरात्मानम् माया परमधार्मिकम् रावणिम् क्रूरकर्माणम् सर्वलोकभयावहम्। विभीषणवचः श्रुत्वा लक्ष्मणः शुभलक्षणः ववर्षशरवर्षेण राक्षसेन्द्रसुतम् प्रति। वृक्षाः शाखामृगाश्चैव द्रुमप्रवरयोधिनः अभ्यधावन्त सहितास्तदनीकमवस्थितम्। राक्षसाश्च शितैर्बाणैरसिभिः शक्तितोमरैः अभ्यवर्तन्त समरे कपि सैन्यजिघांसवः। ससम्प्रहारस्तु मुलः सञ्जज्ञे कपि रक्षसाम् शब्देन महता लङ्काम् नादयन् वै समन्ततः। शस्त्रैश्च विविधाकारैः शितैर्बाणैश्च पादपैः उद्यतैर्गिरिशृङ्गैश्च घोरैराकाशमावृतम्। राक्षसा वानरेन्द्रेषु विकृताननबाहवः निवेशयन्तः शस्त्राणि चक्रुस्ते सुमहद्भयम्। तथैव सकलैर्वृक्षैर्गिरिशृङ्गैश्च वानराः अभिजघ्नुर्निजघ्नुश्च समरे सर्वराक्षसान्। वृक्षवानरमुख्यैश्च महाकायैर्महाबलैः रक्षसाम् युध्यमानानाम् महद्भयमजायत। स्वमनीकम् विषण्णम् तु श्रुत्वा शत्रुभिरर्दितम् उदतिष्ठत दुर्धर्षः सकर्मण्यननुष्ठिते। वृक्षान्धकारान्निर्गत्य जातः क्रोधः स रावणिः आरुरोहरथम् सज्जम् पूर्वयुक्तम् सुसंयतम्। स भीमकार्मुकशरः कृष्णाञ्जनचयोपमः रक्तास्य नयनो भीमो बभौ मृत्युरिवान्तकः। दृष्ट्वैव तु रथस्थन्तम् पर्यवर्तत तद्बलम् रक्षसाम् भीमवेगानाम् लक्ष्मणेन युयुत्सताम्। तस्मिंस्तु काले हनुमानरुजत्स दुरासदम् धरणीधर सङ्काशो महावृक्षमरिन्दमः। स राक्षसानाम् तत्सैन्यम् कालाग्निरिव निर्दहन् चकार बहुभिर्वृक्षैर्निस्संज्ञम् युधि वानरः। विध्वंसयन्तम् तरसा दृष्ट्वैव पवनात्मजम् राक्षसानाम् सहस्राणि हनूमन्तमवाकिरन्। शितशूलधराः शूलैरसिभिश्चासि पाणयः शक्तिहस्ताश्च शक्तिभिः पट्टिशैः पट्टिशायुधाः परिखैश्च गदाभिश्च कुन्तैश्च शुभदर्शनैः शतशश्च शतघ्नीभिरायसैरपि मुद्गरैः घोरैः परशुभिश्चैव भिन्दिपालैश्च राक्षसाः मुष्टिभिर्वज्रकल्पैश्च तलैरशनिसन्निभैः अभिजघ्नुः समासाद्य समन्तात् पर्वतोपमम्। तेषामपि च सङ्क्रुद्धश्चकार कदनम् महत् सददर्श कपिः श्रेष्ठमचलोपममिन्द्रजित् सूदमानमसन्त्रस्तममित्रान् पवनात्मजम्। ससारथिमुवाचेदम् याहि यत्रैष वानरः क्षयमेव हि नः कुर्याद् राक्षसानामुपेक्षितः। इत्युक्तः सारथिस्तेन ययौ यत्र समारुतिः वहन् परमदुर्धर्षम् स्थितमिन्द्रजितम् रथे। सोऽभ्युपेत्य शरान् खड्गान् पट्टिशांश्च परश्वधान् अभ्यवर्षत दुर्धर्षः कपिमूर्धनि राक्षसः। तानि शस्त्राणि घोराणि प्रतिगृह्य समारुतिः रोषेण महताविष्टो वाक्यम् चेदमुवाचः। युध्यस्व यदि शूरोऽसि रावणात्मज दुर्मते वायुपुत्रम् समासाद्य न जीवन् प्रतियास्यसि। बाहुभ्याम् सम्प्रयुध्यस्व यदि मे द्वन्द्वमाहवे वेगम् सहस्व दुर्बुद्धे ततस्त्वम् रक्षसाम् वरः। हनूमन्तम् जिघांसन्तम् समुद्यत शरासनम्
रावणात्मजमाचष्टे लक्ष्मणाय विभीषणः यः स वासवनिर्जेता रावणस्यात्मसम्भवः स एष रथमास्थाय हनूमन्तम् जिघांसति तमप्रतिमसंस्थानैः शरैः शत्रुनिवारणैः जीवितान्तकरैर्घोरैः सौमित्रे रावणिम् जहि इत्येवमुक्तस्तु तदा महात्मा विभीषणेनारिविभीषणेन ददर्शतम् पर्वतसन्निकाशम् रथस्थितम् भीमबलम् दुरासदम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 86तमः सर्गः।